हा, अधुना दृष्ट्वा कृतवती। धन्यवादः। हा, एवम् अत्र पूर्वस्मिन् पाठे वयम् उपपदविभक्तेः वार्तिकद्वयम् एकं सूत्रं च अधीतवन्तः। तत्र द्वितीयायाम् उपपदद्वितीयायां कर्मप्रवचनीयसंज्ञां निमित्तीकृत्य या द्वितीया विधीयते तस्य विधानम् इतः आरप्स्यते। कर्मप्रवचनीययुक्ते द्वितीया इति एकं सूत्रं। तत्र कर्मप्रवचनीय इति काचित् संज्ञा उपयुक्ता। केषाम् इयं कर्मप्रवचनीयसंज्ञा वर्तते, का नाम कर्मप्रवचनीय किं नाम कर्मप्रवचनीयत्वम् इति आदौ विस्तरेण तद् बोधयति। विस्तरेण नाम अत्र नास्ति, विस्तरेण व्याख्यायाम् अस्ति कर्मप्रवचनीयसंज्ञायाः निर्वचनार्थम्। हा, इदम् अधिकारसूत्रं वर्तते। कर्मप्रवचनीयाः अधिकारसूत्रं यथा कारके इति अधिकारसूत्रम्, तदा इदमपि अधिकारसूत्रं प्रथमे अध्याये चतुर्थे पादे अस्ति। कर्मप्रवचनीयाः इति अधिकारः। अतः एतस्य विवरणं किमपि न भवति इत्यधिकृत्य इति वदति भट्टोजीदीक्षितः। इत्यधिकृत्य अर्थात् कर्मप्रवचनीय इति संज्ञाम् अधिकृत्य अनन्तरं ये ये सन्ति तेषां सर्वेषामपि इयं संज्ञा भवति। अधिकारः संज्ञाधिकारः अयं। कीदृशः अधिकारः? संज्ञाधिकारः। संज्ञाधिकारः अर्थात् संज्ञा एव अधिक्रियते इतः आरभ्य। प्रत्ययः संज्ञाधिकारः, तद्धिताः संज्ञाधिकारः, कारके संज्ञाधिकारः, समासः संज्ञाधिकारः इति एवं प्रकारेण संज्ञायाः अधिकारः क्रियते। संज्ञाधिकारात् भिन्नमेकम् उदाहरणं पश्यामश्चेत् अत्र अर्थं वयं ज्ञातुं शक्नुमः। यथा संहितायाम् इति अधिकारः। संहितायाम् इति संज्ञाधिकारः नास्ति। एवं स्त्रियाम् इति अधिकारः, सोऽपि संज्ञाधिकारः नास्ति। स्त्रीत्वविषये एते प्रत्ययाः भवन्ति इति अनन्तरं वदति। संहितायां संहिता वर्णानाम् अत्यन्तं सामीप्यम् उच्चारणम् अस्ति चेत् अनन्तरम् उच्यमानानि कार्याणि भवन्ति। अनन्तरं यानि कार्याणि कथ्यन्ते तानि कार्याणि भवन्ति कदा? संहितायां सत्याम्। अतः संहितायाम् इति अधिकारं वदति। तथा पदस्य इति अधिकारः, सोऽपि अधिकारः संज्ञाधिकारः नास्ति। पदात् संज्ञाधिकारः नास्ति। एवं संज्ञाधिकारः तद्भिन्नः अधिकारः इति अधिकारेषु अपि भेदाः सन्ति। अतः अत्र कर्मप्रवचनीय इति संज्ञाधिकारः इति उक्तत्वात् संज्ञाधिकारः नाम किम्? संज्ञा एव अधिकारत्वेन बहूनाम् एका एव संज्ञा वर्तते। तर्हि किं वदति? आदौ तां संज्ञां वदति, अनन्तरं केषाम् इयं संज्ञा अस्ति इति तत्र अधः पुनः तान् दर्शयति। तथा कर्मप्रवचनीय इति एका संज्ञा, केषां वर्तते इयं संज्ञा? अनु, प्रति, परि, अभि, आङ्, एवम् अधिरीश्वरे सुः पूजायां सु, अपि पदार्थ संभावना अपि, अनु, प्रति, परि, अपि, सु, अधि, अभि एते सर्वेपि वर्तन्ते कर्मप्रवचनीय संज्ञकाः। एतेषां सर्वेषां सर्वदा एकस्मिन्नेव अर्थे कदा भवति कर्मप्रवचनीय संज्ञा? कदा कर्मप्रवचनीय संज्ञा भवति? केषां भवति इति विधानमेव अस्मिन् अधिकारे भवति। एषः अधिकारः प्रथमे अध्याये चतुर्थे पादे 83तम ततः आरम्भः भवति। ततः आरम्भः भवति अयम् अधिकारः। इयञ्च संज्ञा वर्तते इति उक्तं खलु। संज्ञायामपि पाणिनेः लघ्वी संज्ञा महती संज्ञा इति भेदः वर्तते।
महती संज्ञा नाम कारक इति महती संज्ञा, कर्मप्रवचनीय महती संज्ञा, समास महती संज्ञा, सर्वनाम महती संज्ञा, टी लघ्वी संज्ञा, भा लघ्वी संज्ञा, घू लघ्वी संज्ञा। एवं संज्ञासु अपि लाघवं महत्वं। लाघवं नाम लघुत्वं भवति, महत्वं नाम तत्र वर्णानाम् आधिक्यं भवति। किमर्थम् एवं महतीं संज्ञां करोति पाणिनिः इति चेत् यत्र महती संज्ञा भवति तत्र तस्याः संज्ञायाः कश्चन अर्थः भवति। यत्र महती संज्ञा तत्र संज्ञायाः कश्चन अर्थः भवति। पूर्वमिदम् अधीतं कारक इति संज्ञाधिकारे संज्ञिनः निर्देशः कुतो न इति तत्र संशयः आसीत्। संशये सति समाधानं किमुक्तं साधनसमुद्देशे अस्माभिः इदम् अधीतं वाक्यपदीये स्मरन्ति वा केऽपि? अन्वर्थत्वात्। अन्वर्थत्वम् इति उक्तम्। उत्तमम्। अन्वर्थत्वं नाम तस्य स्वरूप शब्दस्य अर्थम् अनुसृत्य विचारः भवति। योगरूढ इति वक्तुं शक्नुवन्ति। अन्वर्थत्वं नाम यथा शब्दः अस्ति शब्दस्य निष्पत्तौ प्रकृतिप्रत्ययविभागो वा नाम अवयवविभागः यथा अस्ति अवयवानां यः अर्थः तस्मिन्नेव अर्थे सः शब्दः रूढः इति अन्वर्थत्वं नाम एवं। महती संज्ञा यत्र भवति तत्र ये ये शब्दाः वर्तन्ते तेषां शब्दानाम् अवयवविभागेन यः अर्थः वस्तुतः सः अर्थः तस्मिन्नेव अर्थे तस्य शब्दस्य प्रयोगः इति। तथा अत्रापि कर्मप्रवचनीय इति महती संज्ञा, अतः अस्याः अपि संज्ञायाः कश्चन अर्थः वर्तते। कर्मप्रवचनीय इत्यस्य अर्थः कः इति चेत् कर्म प्रोक्तवन्तः इति कर्मप्रवचनीय। कर्म, अत्र कर्म इति शब्दस्य अर्थः भवति क्रिया। यद्यपि कर्म इति पाणिनिना कर्तुरीप्सिततमं कर्म इति सूत्रेण काचित् संज्ञा कृता, कर्म इति संज्ञा प्रतिपादिता पाणिनिना। कर्म इति शब्दस्य अन्यः अपि अर्थः वर्तते क्रिया। क्रिया इत्यपि अर्थः। अतः एव कर्मण्येवाधिकारस्ते नाम व्याकरणेन या कर्मसंज्ञा उक्ता तत्रैव अधिकारः तव इति न खलु। कर्मण्येवाधिकारः नाम कः अर्थः? तत्र श्रुतः स्यात् कर्म इति शब्दः। श्रुतो वा न? श्रूयते वा न वा? तर्हि तत्र कर्मण्येवाधिकारस्ते इति श्लोके कर्म इत्यस्य अर्थः कः? कार्यम् इति अर्थः। कर्म नाम कार्यं, क्रिया। अतः अत्र कर्मप्रवचनीया अस्मिन्नपि कर्म इति शब्दस्य अर्थः कः? क्रिया इति अर्थः। कर्म शब्दस्य अर्थः कः? क्रिया। कर्मप्रवचनीयाः नाम कः अर्थः? कर्म प्रोक्तवन्तः। कर्मप्रवचनीय अस्य कः अर्थः? कर्म प्रोक्तवन्तः इति अर्थः। कर्म प्रोक्तवन्तः नाम क्रियां प्रोक्तवन्तः। कर्मप्रवचनीय इत्यस्य अर्थः कः? कर्म प्रोक्तवन्तः इति कर्मप्रवचनीया। के कर्म प्रोक्तवन्तः? कर्म अर्थात् क्रिया इति अवगतं खलु। तर्हि के कर्म प्रोक्तवन्तः? प्रोक्तवन्तः नाम उक्तवन्तः। के उक्तवन्तः क्रियां? ये सम्प्रति क्रियां न वदन्ति। पूर्वं क्रियां वदन्ति, अधुना क्रियां न वदन्ति। के तर्हि सम्प्रति क्रियां न वदन्ति? उदाहरणं वयं पश्यामश्चेत् कर्मलक्षणे द्योत्ये
कर्मप्रवचनीयुक्ते द्वितीया तृतीयार्थे उदाहरणं जपमनुप्रावर्षदिति पर्जन्यो जपमनुप्रावर्षद् अत्रैव अस्ति पर्जन्यः जपम् अनुप्रावर्षत् इति कश्चन प्रयोगः जपमनुप्रावर्षत् जपमनुप्रावर्षन् नाम कः अर्थः जपः कश्चन क्रियते कृतः तदनन्तरं वृष्टिः आगता वृष्टिर्भवति वृष्टिरारब्धा इति अर्थः स्पष्टं वा जपमनुप्रावर्षन् नाम कः अर्थः जपं जपारम्भे अनन्तरं वृष्टिः आरब्धा इति वर्तते अत्र निशमनम् इति काचित् क्रिया वस्तुतः भवेत् अस्मिन् प्रसङ्गे अवगच्छन्ति वा सर्वे किमपि अथवा क्लेशः अस्ति वा जपमनुप्रावर्षद् इति वाक्ये किं वर्तते अनु इति किञ्चिदस्ति तस्य कर्मप्रवचनीयम् इति नामधेयं भवति केन सूत्रेण अनुर्लक्षणे इति सूत्रेण तत् सूत्रं वयम् अग्रे पठिष्यामः आदौ कर्मप्रवचनीय इति शब्दस्य अर्थज्ञानार्थम् इदं वाक्यम् अस्माभिः उदाहरणत्वेन स्वीकृतम् अत्र जप एका क्रिया जपकरणक्रिया अनन्तरं वर्षणक्रिया इति वर्तते अनु इति यः अस्ति एतस्य लक्षण इति अर्थे कर्मप्रवचनीय इति नामधेयम् कर्मप्रवचनीय नाम किम् उक्तं कर्म प्रोक्तवन्तः इति अर्थः इति पूर्वम् अधीतं के प्रोक्तवन्तः कर्म इति चेत् ये अधुना अप्रयुज्यमानाः सन्ति अप्रयुज्यमाना क्रिया परन्तु विद्यमानेन अनुना अत्र विद्यमानः यः अणुः सः अप्रयुज्यमानां कामपि क्रियां बोधयति इति परन्तु एषः पूर्वं कदापि क्रियां न वदति अणु इति यः अस्ति अधुना अप्रयुक्तां कामपि क्रियां बोधयति का सा क्रिया निशमनक्रिया निशमन नाम शान्ति तस्य प्रयोगः अत्र न वर्तते जपमनुप्रावर्षद् इत्यस्य कः अर्थः एवं वक्तव्यः अधुना वक्तव्यः इति चेत् जपकरण अनन्तरं तस्य शान्ति अनन्तरं वृष्टिः आरब्धा इति वस्तुतः तत्र अर्थः विवक्षितः करणानन्तरं जपस्य शान्ति नाम शान्ति अनन्तरं निशमनानन्तरं अधुना का क्रिया आरब्धा वर्षणक्रिया आरब्धा निशमन इति या क्रिया वर्तते सा क्रिया वस्तुतः तत्र नोपयुक्ता तां क्रियाम् अधुना अनु इति यः अस्ति एषः वदति अतः एतस्य का संज्ञा कर्मप्रवचनीय इति संज्ञा अवगतं वा इदम् सर्वे अवगतवन्तः वा अन्यः कश्चन क्लेशः अस्ति अत्र न्यासकारेणापि किञ्चिदुक्तं तदपि अहं वक्तुमिच्छामि क्षणमेव कर्मप्रवचनीय वचनं किमर्थम् अनुलक्षणं अत्र न्यासकारेण सम्यक् प्रतिपादितम् अतः तदपि अहं दर्शयितुम् इच्छामि
एतत् किमर्थम् एवं चलति? पूर्वमेव उद्घाटितम्। कर्मप्रवचनीयम्। कर्मप्रवचनीयाः इति वक्ष्यमाणानां संज्ञिनां बहुत्वात् बहुवचनेन निर्देशः भवति। महत्याः संज्ञायाः करणस्य एतत् प्रयोजनम् अन्वर्थसंज्ञा यथा विज्ञायेत। कर्म प्रोक्तवन्तः कर्मप्रवचनीयाः इति। भूते कृत्यल्युटो बहुलम् इति कर्तरि अनीयर् कर्मशब्दः क्रियावचनः। के च कर्म प्रोक्तवन्तः ये सम्प्रति क्रियां नत्वाहुः। तदेवम् अन्वर्थसंज्ञाकरणद्वारेण ये क्रियां द्योतितवन्तः न तु प्रोक्तवन्तः ये च सम्प्रति क्रियां न तु आहुः। तदेवम् अन्वर्थसंज्ञाकरणद्वारेण ये क्रियां द्योतितवन्तः न तु सम्प्रति द्योतयन्ति ते कर्मप्रवचनीयसंज्ञा भवन्ति इत्युक्तं भवति। किं तर्हि सम्बन्धविशेषं? यथा शाकल्यस्य संहिताम् अनुप्रावर्षत् इत्यत्र हि निशमनक्रियया संहिताप्रवर्षणयोः यः सम्बन्धः उपजनितः हेतुहेतुमद्भावलक्षणः तम् अनुशब्दः द्योतयति। कर्मप्रवचनीयसंज्ञायां सत्यां कर्मप्रवचनीययुक्ते द्वितीया इति द्वितीया भवति। क्रियापदं यथा प्रादेशं विपरीच्यते सति प्रादेशमितिवत् कारकविभक्तिप्रसङ्गः संहितामिति चाकल्यं न हि अत्र अनुः अनुभूयते इत्यादाय क्रियाविशेषणं द्योतयति क्रियापदाभावः नापि षष्ठीत्वसम्बन्धमाशश्च नापि क्रियापदमाक्षिपति। संहिताप्रवर्षणयोः यः शेषसम्बन्धः द्वितीयाभिहितः तं विशेषे अवस्थापयति। हेतुहेतुमद्भावेन रूपेण विशिष्टक्रियाजनितत्वेन वा सम्बन्धस्य तत्सन्निधौ सम्प्रत्ययात् संहिताम् अनुनिशम्य प्रावर्षत्। पदमञ्जर्याम् उक्तम् भवतु। अत्र विषयः कः इति चेत् उक्तं खलु कर्म प्रोक्तवन्तः। कर्म नाम क्रियां प्रोक्तवन्तः। के क्रियां प्रोक्तवन्तः इति चेत् ये अधुना कथञ्चित् अनु इत्यादयः श्रूयन्ते ये एते कर्म क्रियां प्रोक्तवन्तः इति। वस्तुतः तत्र सा क्रिया न वर्तते परन्तु क्रियां वदन्ति एते अनु इत्यादयः एते क्रियां वदन्ति तेषां कर्मप्रवचनीयसंज्ञा इति। उदाहरणं जपमनुप्रावर्षत् तथैव अत्रापि संहितामनुप्रावर्षत् इति किञ्चित् वाक्यं। संहिताम् अनुप्रावर्षत् संहितामनुप्रावर्षत् नाम संहिताम् अनुनिशम्य प्रावर्षत् संहिताम् अनुनिशम्य प्रावर्षत् इति अर्थः। संहिताम् अनुनिशम्य नाम संहितायाः समापनात् परम् इति। तत्र अनुनिशम्य इति निशमनक्रिया या वर्तते सा क्रिया वस्तुतः न प्रयुक्ता। अप्रयुक्ता अपि सा क्रिया या वर्तते तां क्रियाम् अनु इति एषः यः शब्दस्वरूपः अयं बोधयति। अतः एतस्य कर्मप्रवचनीय इति नामधेयम्। अवगतं वा?
अत्र पश्यन्तु इतोपि विस्तरेण दत्तम् एकवारं पश्यामश्चेत् अत्र बालमनोरमायाम् एतादृशं विवरणं नास्ति अतः पदमञ्जरी आधारेण पठामः ये प्रयुज्यमाने क्रियापदे अनुभूयते कम्बलः इत्यादौ क्रियाविशेषं द्योतितवन्तः न सम्प्रति क्रियाविशेषं द्योतयन्ति किं तर्हि सम्बन्धविशेषं तद्यथा चाकल्यस्य संहितामनुप्रावर्षद् इति कः प्रश्नः क्रियां प्रोक्तवन्तः इति पूर्वम् उक्तवन्तः के च कर्म प्रोक्तवन्तः ये प्रयुज्यमाने क्रियापदे अनुभूयते कम्बलः इत्यादौ क्रियाविशेषं द्योतितवन्तः नाम प्रयुज्यमाने क्रियापदे यत्र क्रियापदस्य उपयोगः क्रियते यथा अनुभूयते कम्बलः अनुभूयते अत्र भूयते इति क्रियापदस्य प्रयोगे सति क्रियां प्रोक्तवन्तः अनु इति कर्मविशेषं क्रियाविशेषं बोधितवन्तः ये च कर्म प्रोक्तवन्तः अर्थात् ये क्रियां प्रोक्तवन्तः अर्थात् क्रियापदे उपयुक्ते सति क्रियापदस्य उपयोगे कृते सति ये प्रादयः वर्तन्ते ते क्रियाविशेषं द्योतितवन्तः न सम्प्रति क्रियाविशेषं द्योतयन्ति ते अत्र एतेषु नाम जपमनुप्रावर्षत् वृक्षमनुविद्योतते विद्युत् इत्यादिषु वाक्येषु क्रियाविशेषं न द्योतयन्ति अवगतो वा क्रियां प्रोक्तवन्तः नाम पूर्वं क्रियाविशेषं द्योतितवन्तः कुत्र क्रियापदप्रयोगे सति अधुना तथा क्रियाविशेषं न बोधयन्ति ये प्रादयः नाम येषां कर्मप्रवचनीयसंज्ञा उक्ता ते किं कुर्वन्ति अधुना सम्बन्धविशेषं बोधयन्ति अधुना एते क्रियाविशेषं न बोधयन्ति किं तर्हि सम्बन्धविशेषं बोधयन्ति यथा चाकल्यस्य संहितामनुप्रावर्षत् इति एकं वाक्यम् अत्र अनुः अनुभूयते इत्यादौ इव क्रियाविशेषं न द्योतयति चाकल्यस्य संहितामनुप्रावर्षदिति वाक्ये अनु इति यः अस्ति अयम् अनुभूयते इत्यत्र विद्यमान अनु इव क्रियाविशेषं न द्योतयति किं तर्हि किमर्थम् अत्र क्रियाविशेषं न द्योतयति क्रियापदाभावात् जपमनुप्रावर्षत् संहितामनुप्रावर्षदिति प्रयोगेषु अनु अनन्तरं क्रियायाः योगः एव नास्ति अतः अत्र अनु इति यः अस्ति सः क्रियाविशेषं न द्योतयति नापि षष्ठीवत् सम्बन्धमाचष्टे षष्ठीवत् नाम षष्ठी यथा सम्बन्धसामान्ये विधीयते तथा अत्र कमपि सम्बन्ध सामान्यतया सम्बन्धं न बोधयति संहिताम् इति द्वितीयायाः तदर्थत्वात् किमर्थं सम्बन्धं नाचष्टे इति वदति अत्र संहिताम् इति या द्वितीया अस्ति सा एव द्वितीया सम्बन्धार्थं बोधयति इति अवगच्छन्ति न वा सर्वे अवगच्छन्ति वा क्लेशम् अनुभवन्ति अवगमने अवगच्छन्ति खलु अत्र नापि क्रियापद किं संहिताम् इति द्वितीयायाः तदर्थत्वात् द्वितीयायाः तदर्थत्वात् नाम चाकल्यस्य संहिताम् इति प्रयोगे संहिताम् इत्यत्र या द्वितीया तस्याः द्वितीयायाः कः अर्थः सम्बन्धः अर्थः अतः पुनः अनु इति यः अस्ति एषः सम्बन्धार्थं न बोधयति इति वदति नापि क्रियापदमाक्षिपति क्रियापदं न आक्षिपति नाम क्रियापदस्य आक्षेपः नास्ति अत्र यथा प्रादेशं विपरिलिखति इति प्रयोगः विशब्दः विमानक्रियां प्रादेशं विमाय परिलिखति प्रादेशं विपरिलिखति इति वाक्ये वि इति यः अस्ति सः प्रादेशं विमाय परिलिखति इति अर्थं बोधयति वि इति यः वर्तते सः अन्यां कामपि क्रियाम् आक्षिपति
तथा संहितामनुप्रावर्षति इति वाक्ये अनु इति यः अस्ति सः कामपि क्रियां न आक्षिपति तेन सह किं तर्हि करोति कमपि सम्बन्धविशेषं बोधयति तथा हि सति प्रादेशमितिवत् कारकविभक्तिप्रसङ्गः शेषसम्बन्धस्य वा प्रतीतिप्रसङ्गः तदेवम् अनुः संहिताप्रवर्षणयोः यः शेषसम्बन्धः द्वितीयाभिहितः तं विशेषे अवस्थापयति अत्र प्रयुक्तः यः अनु इति शब्दः एषः किं करोति संहिता प्रावर्षणम् इति एता उभावपि स्तः अनयोः यः शेषसम्बन्धः द्वितीयाभिहितः अनयोः यः सम्बन्धः संहिता प्रावर्षणयोः यः सम्बन्धः सः केनाभिहितः संहिताम् इत्यत्र विहितेन द्वितीयाविभक्तिप्रत्ययेन अभिहितः तं सम्बन्धं विशेषे अवस्थापयति सः सम्बन्धः कीदृशः इति अनु यः प्रयुक्तः सः बोधयति कः सः सम्बन्धः हेतुहेतुमद्भावेन रूपेण विशिष्टक्रियाजनितत्वेन वा सम्बन्धस्य तत्तत् सन्निधौ सम्प्रत्ययात् संहिताम् अनुनिशम्य प्रावर्षद् इति तत्र किं करोति अयम् अनु इति संहिता प्रावर्षणयोः यः शेषसम्बन्धः तस्य विशेषे अवस्थापयति तत्र विशेषं दर्शयति कः सः सम्बन्धः हेतुहेतुमद्भावरूपसम्बन्धः विशिष्टक्रियाजनितत्वेन वा हेतुहेतुमद्भावेन रूपेण विशिष्टक्रियाजनितत्वेन वा सम्बन्धस्य तत्सन्निधौ सम्प्रत्ययात् निशमनक्रिया सम्बन्धस्य विशिष्टक्रियाजनितत्वेन निशमनक्रियाजनितत्वेन सम्बन्धस्य तत्सन्निधौ सम्प्रत्ययात् अर्थात् अत्र संहिता प्रावर्षण अनयोः उभयोः यः हेतुहेतुमद्भावसम्बन्धः नाम हेतुमदस्ति वर्षणं हेतुः वर्तते संहिता तत्र अनु इति किं वदति निशमनक्रियां समापनक्रियां बोधयति एवम् अत्र विद्यमानः अयम् अनुः उभयोः हेतुहेतुमद्भावसम्बन्धं विशेषेण बोधयति अतः एतस्य कर्म प्रवचनीयम् इति संज्ञा इदम् अवगतं वा प्रादेशं विपरिलिखति इति तत्र एकवारं पुनः प्रादेशं विपरिलिखति प्रादेशं विपरिलिखति अत्र किमपेक्षते कथं तत् कर्मप्रवचनीयः न तत्र कर्मप्रवचनीयत्वं कथं नास्ति इति चेत् प्रादेशं वि इति यदस्ति वि इति प्रयोगः यः कृतः सः अन्यां कामपि क्रियाम् आक्षिपति तथा क्रियाक्षेपणेन प्रादेश इत्यत्र कारके अर्थे द्वितीया विभक्तिः अवगतं वा एवम् अस्तु अवगतम् अत्र किमुक्तं तथा हि सति प्रादेशमितिवत् कारकविभक्तिप्रसङ्गः शेषसम्बन्धस्य वा प्रतीतिः सति प्रादेशम् सर्वैः एषः विषयः अवगतो वा अथवा संशयाः सन्ति सर्वे अवगतवन्तो वा न वा सम्प्रत्ययात् नाम सम्यक् ज्ञानं प्रत्ययः नाम ज्ञानम् इति अर्थः खलु सम्यक् ज्ञानं
उक्तं च क्रियायाः द्योतकः नायं न सम्बन्धस्य वाचकः नापि क्रियापदाक्षेपी सम्बन्धस्य तु भेदकः इति क्वचित् प्रवृत्तिनिमित्ताभावेऽपि वचनसामर्थ्याद् इयं संज्ञा प्रवर्तते यथा सुपूजायाम् अतिरतिक्रमणे च इति भवति। किं वदति क्रियायाः इयं कारिका अस्ति, एषा कारिका वाक्यपदीये उक्ता। क्रियायाः द्योतकः अयं क्रियायाः द्योतकः नास्ति, यथा अनुभूयते कम्बलः इत्यत्र अनु इति क्रियायाः द्योतकः वर्तते, तथा नास्ति कर्मप्रवचनीयसंज्ञकः। सम्बन्धस्य न वाचकः, एषः सम्बन्धवाचकोऽपि नास्ति, सम्बन्धं न बोधयति, सम्बन्धविशेषं बोधयति खलु। नापि क्रियापदाक्षेपी, क्रियापदस्य आक्षेपमपि न करोति, कः तर्हि सम्बन्धस्य तु भेदकः इति कर्मप्रवचनीयस्य लक्षणं वाक्यपदीये उक्तम्। परन्तु इदं लक्षणं सर्वत्र सर्वेषु कर्मप्रवचनीयेषु प्रवर्तते वा इति चेन्न। क्वचित् प्रवृत्तिनिमित्ताभावेऽपि वचनसामर्थ्याद् इयं संज्ञा प्रवर्तते यथा सुपूजायाम्। अनन्तरं कानिचन सूत्राणि आयान्ति, तत्र अधिरीश्वरे सुपूजायाम् अतिरतिक्रमणे इति एतैः सूत्रैः सु अति अधि एतेषां सर्वेषां कर्मप्रवचनीयसंज्ञा उक्ता। यद्यपि कर्मप्रवचनीयस्य लक्षणम् इत्थम् एतावता प्रतिपादितं, परन्तु तत्र तादृशं लक्षणं वयं द्रष्टुं न शक्नुमः। कथं तर्हि तत्र तेषां कर्मप्रवचनीयसंज्ञा इति चेत् वचनसामर्थ्यात्। पाणिनिना तेषां तथा तेषु अर्थेषु कर्मप्रवचनीयसंज्ञा भवति इति उक्तत्वादेव तेषां कर्मप्रवचनीयसंज्ञा भवति। एवं कर्मप्रवचनीयसंज्ञाकरणस्य किं प्रयोजनम् इति चेत् कर्मप्रवचनीयसंज्ञा अस्ति चेत् तत्र उपसर्गसंज्ञा वा गतिसंज्ञा वा न भवति इति एकः विशेषः। अवगतो वा? यत्र कर्मप्रवचनीयसंज्ञा भवति अनु प्रति परि एते सर्वेपि वस्तुतः क्रियायोगे गतिसंज्ञाम् एवम् उपसर्गसंज्ञां च प्राप्नुवन्ति, परन्तु एतेषां कर्मप्रवचनीयसंज्ञा भवति एतेषु अर्थेषु इति वदति चेत् तत्र कर्मप्रवचनीयसंज्ञा एव, न तु गतिसंज्ञा न वा उपसर्गसंज्ञा भवति। अतः गतिसंज्ञाबाधनाय उपसर्गसंज्ञाबाधनाय च एवं कर्मप्रवचनीयसंज्ञा क्वचित् उक्ता, परन्तु तत्र कर्मप्रवचनीयस्य लक्षणं वयं द्रष्टुं न शक्नुमः। एतावता अत्र समापयामः। अवशिष्टं श्वः पठिष्यामः।